श्रीवाराहीसहस्रनामस्तोत्रम्। देव्यं वाचा श्रीकण्ठकरुणासिन्धो दीनबन्धो जगत्पते भूतिभूषितसर्वाङ्ग परात्परतर प्रभो कृताञ्जलिपुटा भूत्वा पृच्छाम्येकं दयानिधे आद्याय चित्स्वरूपाय निर्विकारा निरञ्जना बोधातीता ज्ञानगम्या कूटस्थानन्दविग्रहा अग्राह्यातीन्द्रिया शुद्धा निरीहा स्वावभासिका गुणातीता निष्प्रपञ्च ह्यवाङ्मनसगोचरा प्रकृतिर्जगदुत्पत्तिस्थितिसंहारकारिणी रक्षार्थं जगतो देवकार्यार्थं वासुरद्विषां नासाय धत्ते सा देहं तत्तत्कार्यैकसाधकम् तत्र भूधरणार्थाय यज्ञविस्तारहेतवे विद्युत्केशहिरण्याक्ष बालाकादिवधाय च आविर्बभूव या शक्तिर्घोरा भूदाररूपिणी वाराही विकटाकार दानवासुरनाशिनी सद्यः सिद्धिकरी देवी घोराद्घोरतरा शिवा तस्या सहस्रनामाख्यं स्तोत्रं मे समुदीरया कृपालेशोऽस्ति मयि चेद्भाग्यं मे यदि वा भवेत् अनुग्राह्या यद्यहं स्यां तदा वद दयानिधे। ईश्वरं वाचा साधु साधु वरारोहे धन्या बहुमतासि मे शुश्रूषया समुत्पन्न भक्तिः श्रद्धान्विता तव सहस्रनामवाराह्य सर्वसिद्धिविधायि च तव चेन्न प्रवक्ष्यामि प्रिये कस्य वदाम्यहम् किं तु गोप्यं प्रयत्नेन संरक्ष्य प्राणतोऽपि च विशेषतः कलियुगे न देयं यस्य कस्यचित् सर्वेऽन्यथा सिद्धिभासो भविष्यन्ति वरानने। ॐ अस्य श्रीवाराहीसहस्रनामस्तोत्रस्य महादेवऋषिः अनुष्टुप् छन्दः वाराही देवता ऐं भीषं क्रों शक्तिः हुं कीलकं मम सर्वार्थसिद्ध्यर्थे जपे विनियोगः। ॐ वाराही वामनी वाम भगला वासवी वसुः वैदेही वीरसूर्भाला वरदा विष्णुवल्लभा वन्दिता वसुधावस्या व्यात्तास्या वंशिनी बला वसुन्धरा वीतिहोत्रा वीतरागा विहायसी सर्वाकनिप्रिया काम्या कमला काञ्चनी रमा धूम्रा कपालिनी वामा कुरुकुल्ला कुलावती याम्याग्नेयधरा धन्या धर्मिणी ध्यानिनी ध्रुवा धृतिर्लक्ष्मीर्जया तुष्टिः शक्तिर्मेधा तपस्विनी वेधा जया कृतिः कान्तिः स्वाहा शान्तिर्धमारतिः लज्जा मतिः स्मृतिर्निद्रा तन्त्रा गौरी शिवा स्वधा चण्डी दुर्गा भया भीमा भाषा भामा भयानका भूदारा भयहा भीरुर्भैरवी भङ्गरा भटी। जुर्झुरा घोषणा घोरा घोषिणी घोणसंयुता घना घना घर्जरा च घोणयुक्ता घनासिनी पूर्वाग्नेयी तु याम्या वायुव्युत्तरवारुणी ऐसान्यूर्ध्वाधः स्थिता च पृष्ठदक्षाग्रवामगा हृन्नाभिब्रह्मरन्ध्रार्क स्वर्गपातालभूमिगा ऐं श्रीं ह्रीं क्लीं तीर्थगतिः प्रीतिर्दीर्घिकलाव्यया ऋग्यजुःसामरूपा च पराप्रोत्रिण्युदुम्बरा गदासिशक्तिचापेषु शूलचक्रष्टिधारिणी जरती युवती बाला चतुरङ्गबलोत्कटा सत्याक्षरा निधिर्नेत्री धात्री पोत्री परापटुः क्षेत्रज्ञा कम्पिनी ज्येष्ठा दुराधर्षा धुरन्धरा मालिनी मानिनी माता माननीया मनस्विनी मदोत्कटा मन्युकरी मनुरूपा मनोजवा मेदस्विनी मध्यरता मधुपा मङ्गलामरा माया माता मयहरि मृडानी महिलामृतिः महादेवी मोहहरि मञ्जुर्मृत्युञ्जयामला मांसला मानवामूला महारात्रिर्मदालसा मृगाङ्का मेनका मान्या महिषघ्नी मदन्तिका मूर्छा मोहमृषा मोघा मदमृत्युमलापहा सिंहर्क्ष्यमहिषव्याघ्रमृगक्रोडाननाधुनी धरणी धारिणी धेनु धरित्री धावनी धवा धर्मध्वना ध्यानपरा धनधान्यधरा प्रदा पापदोषरिपुव्याधिनाशिनी सिद्धिदायिनी कलाकाष्ठाक्षमापक्षा हस्त्रुटिश्वासरूपिणी समृद्धा सुभुजा रौद्री राधारागारमारणिः रामारतिप्रियारुष्टा रक्षिणी रविमध्यगा रजनी रमणी रेवा रङ्किनी रञ्जिनी रमा रोषारोषवती रूक्षा करिराज्यप्रदारता रूक्षा रूपवती रास्या रुद्राणी रणपण्डिता गङ्गा च यमुना चैव सरस्वती स्वसूर्मधुः गण्डकी तुङ्गभद्रा च कावेरी कौशिकी पटुः कट्वोरगवती चारा सहस्राक्षा प्रतर्धना सर्वज्ञा साङ्करी शास्त्री जटाधारिण्ययोरदा यावनी सौरभी कुब्जा वक्रतुण्डावधोध्यता चन्द्रपीडा वेदवेद्या शङ्खिनी नीललोहिता ध्यानातीता परिच्छेद्या मृत्युरूपा त्रिवर्गदा अरूपा बहुरूपा च नानारूपा नतानना वृषा कपिर्वृषारूढा वृषेशी वृषवाहना वृषप्रिया वृषावर्ता वृषपर्वा वृषाकृतिः कोदण्डिनी नागचूडा चक्षुष्या परमार्थिका दुर्वासा दुर्गहा देवी दुरावासा दुरारिहा दुर्गा राधा दुःखहन्त्री दुराराध्या दवीयसी। दुरावासा दुष्प्रहस्ता दुष्प्रकम्पा दुरूहिणी। सुवेणी रमणी श्यामा मृगव्यादार्घतापिनी। उग्रातार्क्षी पाशुपति कौणपी कुणपासना। कपर्दिनी कामकामा कमनीया कलोज्ज्वला। कासावहृत्कारकानि कम्बुकण्ठीकृतागमा। कर्कसा कारणाकान्ता कल्पा कल्पा कटं कटा। श्मशाननिलया भिन्ना गजारूढा गजापहा। तत्प्रिया तत्पराराय स्वर्भानुः कालवंशिनी। शाखा विशाखा गोशाखा सुशाखा शेषशाखिनी। व्यङ्गा शुभाङ्गा वामाङ्गा नीलाङ्गानङ्गरूपिणी। साङ्गोपाङ्गा च सारङ्गा शुभाङ्गा रङ्गरूपिणी। भद्रा सुभद्रा भद्राक्षी सिंहिका विनतादितिः। हृद्या वद्या सुपद्या च गद्यपद्यप्रिया प्रसूः। चर्चिका भोगवत्यम्बा सारसी सबरी नटी। योगिनी पुष्कलानन्ता परासाङ्ख्या सची सती। निम्नगा निम्ननाभिश्च सहिष्णुर्जागृती लिपिः। दमयन्ती दमीदण्डो दण्डिनी दारदायिका। दीपिनी दाविनी धात्री दक्षकन्या दम्याधरत्। दाहिनी द्रविणी दर्वी दण्डिनी दण्डनायिका। दानप्रिया दोषहन्त्री दुःखदारिद्र्यनाशिनी। दोषदा दोषक्रुद्धोग्ध्री दोहती देविका धना। दर्वीकरी दुर्वलिता दुर्युगाद्भयवादिनी। चराचरानन्तवृष्टिरुन्मत्ता कमलालसा। तारिणी तारकान्तार परमात्माब्जलोचना। इन्दुर्हिरण्यकवचा व्यवस्था व्यवसायिका। ईशनन्दा नदीनागी यक्षिणी सर्पिणी वरी। सुधासुरा विश्वसः सुवर्णाङ्गदधारिणी। जननी प्रीतिभागेसि साम्राज्ञी संविदुत्तमा। अमेयारिष्टधमनि पिङ्गळालिङ्गधारिणी। चामुण्डा प्लाविनी हाला बृहज्ज्योतिरुरुक्रमा। सुप्रतीका च सुग्रीवा हव्यवाहा प्रलापिनी। नभस्या माधवी ज्येष्ठा शिशिरा ज्वालिनी रुचिः। शुक्ला शुक्रा शुचा शोका सुखी भेकी पिकी बकी। पृषदस्वानभो योनिः सुप्रतीका विभावरी। गर्विता गुर्विणी गण्या गुरुर्गुरुधरी गया। गन्धर्वी गणिका गुन्ध्रा कारुडी गोपिकाग्रगा। गणेशी गामिनी गन्ता गोपतिर्गन्धिनी गवी। गर्जिता गाननी गोना गोरक्षा गोविदां गतिः। ग्रातिकी घ्रदिकृद्गोष्ठी गर्भरूपा गुणैषिणी। पारस्करी पाञ्चनदा बहुरूपा विरूपिका। ऊहा व्यूहा दुरूहा च सम्मोहा मोहहारिणी। यज्ञविग्रहिणी यज्ञ। यायजूकायसस्विनी। अग्निष्टोमात्यग्निष्टोम वाजपेयश्च षोडशी। पुण्डरीकास्वमेधश्च राजसूयश्च नाभसः। स्विष्टकृद्बहुसौवर्णो गोसवश्च महाव्रतः। विश्वजिद्ब्रह्मयज्ञश्च प्राजापत्यशिलायवः। अश्वक्रान्ता रथक्रान्ता विष्णुक्रान्ता विभावसुः। सूर्यक्रान्ता गजक्रान्ता बलिभिन्नाघयज्ञकः। सावित्री चार्थसावित्री सर्वतो भद्रवारुणा। आदित्यामय गोदोह गवामय मृगामया। सर्पमयः कालपिञ्जः कौण्डिन्योपनागाहलः। अग्निविद्वादसाहस्वोपांसुः सोमविधोहनः। अश्वप्रतिग्रहो बर्हिरतोऽभ्युदयरुद्धिराट्। सर्वस्वदक्षिणो दीक्षा सोमाख्या समिदाह्वयः। कटायनश्च गोदोहः स्वाहाकारस्तनूनपात्। दण्डापुरुषमेधश्च स्येनो वज्र इषुर्यमः। अङ्गिराः कङ्कभेरुण्ड चान्द्रायणपरायणा। ज्योतिष्टोमः कुदोदर्शो नन्द्याख्यः पौर्णमासिकः। गजप्रतिग्रहो रात्रिः सौरभः साङ्कलायनः। सौभाग्यकृच्चकारीशो वैदलायनरामटौ। शोचिष्कारी नाचिकेतः शान्तिकृत्पुष्टिकृत्तथा। वैनतेयोच्चाटनौ च वशीकरणमारणे। त्रैलोक्यमोहनो वीरः कन्दर्पबलसातनः। शङ्खचूडो गजच्छायो रौद्राख्यो विष्णुविक्रमः। भैरवः कवहाख्यश्चावभृथोष्टकपालकः। स्रौषट्वौषट्वषट्कारः पाकसंस्थापरिसृती। चयनो नरमेधश्च कारीरीरत्नदानिका। सौत्रामणी च भारुन्द बार्हस्पत्यो बलङ्गमः। प्रचेता सर्वसत्रश्च गजमेधः करम्भकः। हविस्संस्था सोमसंस्था पाकसंस्था गरुत्मती। सत्यसूर्यश्चमसः सृक्सृवोलूखलमेक्षणी। चपलो मन्थनी मेढि योपप्राग्भंसकुञ्चिका। रश्मिरंसुश्च दोभ्यश्च वारुणोदः पविकुता। आप्तोर्यामो द्रोणकलशो मैत्रावरुण आश्विनः। पात्नीवतश्च मन्थी च हारियोजन एव च। प्रतिप्रस्थानशुक्रौ च सामिधेनी समित्समा। होताध्वर्युस्तथोद्घात नेता त्वष्टा च योत्रिका। आग्नीद्रोच्छावकाष्ठावग्रावस्तुत्प्रतर्दकः। सुब्रह्मण्यो ब्राह्मणश्च मैत्रावरुणवारुणौ। प्रस्तोता प्रतिप्रस्थाता यजमानो ध्रुवन्त्रिका। आमिक्षा पृषदाज्यं च हव्यं कव्यं च रुःपयः। जुहुद्ग्रावोपभृद्ब्रह्म त्रयी त्रेता तरस्विनी। पुरोडासपशुकर्ष प्रोक्षणी ब्रह्मयज्ञिनी। अग्निजिह्वा दर्भरोम ब्रह्मशीर्षा महोदरी। अमृतप्राश्रिका नारायणी नग्नादिगम्बरा। ओंकारिणी चतुर्वेदरूपा श्रुतिरनुल्बणा। अष्टादशभुजारम्भ सत्या गगनचारिणी। भीमवक्त्र महावक्त्र कीर्तिरा कृष्णपिङ्गळा। कृष्णमूर्धा महामूर्धा घोरमूर्धा भयानना। घोरानना घोरजिह्वा घोररावा महाव्रता। दीप्तास्या दीप्तनेत्रा च चण्डप्रहरणा झटी। सुरभी सौलभी वीचि छाया सन्ध्या च मांसला। कृष्णा कृष्णाम्बरा कृष्ण सारङ्गिणी कृष्णवल्लभा। त्रासिनी मोहिनी द्वेष्य मृत्युरूपा भयापहा। भीषणा दानवेन्द्रघ्नि कल्पकर्ताक्षयं करी। अभया पृथिवी साध्वी केशिनी व्याधिजन्मः। अक्षोभ्याह्लादिनी कन्या पवित्रारोपिणी शुभा। कन्यादेवी सुरादेवी भीमादेवी मदन्तिका। शाकम्भरी महाश्वेता धूम्रा धूम्रेश्वरीश्वरी। वीरभद्रा महाभद्रा महादेवी महासुरी। श्मशानवासिनी दीप्ता चितिसंस्था चितिप्रिया। कपालहस्ता खट्वाङ्गी खड्गिनी शूलिनी हली। कान्तारिणी महायोगी योगमार्गा युगग्रहा। धूम्रकेतुर्महास्यायुर्युगानां परिवर्तिनी। अङ्गारिण्यं कुशकर घण्टावर्णा च चक्रिणी। वेताळी ब्रह्मवेताळी महावेताळिका तथा। विद्याराज्ञी मोहराज्ञी महाराज्ञी महोदरी। भूतं भव्यं भविष्यं च सांख्यं योगस्तपोदमः। अध्यात्मं छादिदैवं छादिभूतां स एव च। घण्टारवा विरूपाक्षि सिकिविच्छ्रीछयप्रिया। खड्गशूलगदाहस्ता महिषासुरमर्दिनी। मातङ्गी मत्तमातङ्गी कौशिकी ब्रह्मवादिनी। उग्रतेजा सिद्धसेना जृम्भिणी मोहिनी तथा। जया च विजया चैव विनता कद्रुरेव च। धात्री विधात्री विक्रान्त ध्वस्ता मूर्छा च मूर्छनी। दमनी धर्मिणी दम्या छेदिनी तापिनी तपी। बन्धिनी बाधिनी बन्धा बोधातीता बुधप्रिया। हरिणी हारिणी हन्त्री धरिणी धारिणी धरा। विसाधिनी साधिनी च सन्ध्या सङ्गोपनी प्रिया। रेवती कालकर्णी च सिद्धिर्लक्ष्मीरुरन्धती। धर्मप्रिया धर्मरतिः धर्मिष्ठा धर्मचारिणी। व्युष्टिख्यातिसिनी वाली। कुहू ऋतुमती मृतिः। त्वाष्ट्री वैरोचनी मैत्री नीरजा कैटभेश्वरी। भ्रमणी भ्रामणी भ्राम भ्रमरी भ्रामरी भ्रमा। निष्कला कलहानीता कौलाकारा कळेबरा। विद्युज्जिह्वा वर्षिणी च हिरण्याक्षनिपातिनी। जितकामा कामृगया कोला कल्पाङ्गिनी कला। प्रधाना तारका तारा हितात्मा हितभेदिनी। दुरक्षरा परब्रह्म महादाना महाहवा। वारुणी व्यरुणी वाणी वीणा वेणी विहङ्गमा। मोदप्रिया मोदकिनी प्लवनी प्लाविनी प्लुतिः। अजरा लोहितालाक्षा प्रतप्ता विश्वभोजिनी। मनोबुद्धिरहङ्कारः क्षेत्रज्ञा क्षेत्रपालिका। चतुर्वेदा चतुर्भार चतुरन्ता चरुप्रिया। चर्विणी चोरिणी चारि सांकरी चर्मभैरवी। निर्लेपा निष्प्रपञ्चा च प्रशान्ता नित्यविग्रहा। स्तव्या स्तवप्रिया व्याळ गुरुराश्रितवत्सला। निष्कळङ्का निरालम्बा निर्द्वन्द्वा निष्परिग्रहा। निर्गुणा निर्मला नित्या निरीहा निरघानवा। निरिन्द्रिया निराभासा निर्मोहा नीतिनायिका। निरिन्धना निष्कला च लीलाकारा निरामया। मुण्डा विरूपा विकृता पिङ्गलाक्षी गुणोत्तरा। पद्मगर्भा महागर्भा विश्वगर्भा विलक्षणा। परमात्मा परेशानि परापारा परं तपा। संसारसेतुः क्रूराक्षि मूर्छा मुक्ता मनुप्रिया। विस्मया दुर्जया दक्षा धनुहन्त्री दयालया। परब्रह्मानन्दरूपा सर्वसिद्धिविधायिनी। एवमुड्डामरातन्त्रान्मयोद्धृत्य प्रकाशितं। गोपनीयं प्रयत्नेन नाख्येयं यस्य कस्यचित्। यदीच्छसि द्रुतं सिद्धिमैश्वर्यं चिरजीविताम्। आरोग्यं नृपसम्मानं धानान्यस्य तु कीर्तयेत्। नाम्नां सहस्रं वाराह्य मया ते समुदीरितं। यः पठेच्छृणुयाद्वापि सर्वपापैः प्रमुच्यते। अश्वमेधसहस्रस्य वाजपेयशतस्य च। पुण्डरीकायुतस्यापि फलं पाठात् प्रजायते। पठतः सर्वभावेन सर्वास्युसिद्धयः करे। जायते महदैश्वर्यं सर्वेषां दयितो भवेत्। घनसारायते वह्निरगाधोऽब्धिकणायते। सिद्धयश्च तृणायन्ते विषमप्यमृतायते। हारायन्ते महासर्पा सिंहक्रीडा मृगायते। दासायन्ते महीपाल जगन्मित्रवरायते। त्रायथेऽखिलं। तस्मान्नाम्नां सहस्रेण स्तुता सा जगदम्बिका। प्रयच्छत्यखिलान् कामान् देहां ते परमां गतिम्। इति उड्ढामरतन्त्रे श्री आदिवराही सहस्रनामस्तोत्रं सम्पूर्णम्। आदिवराही स्तोत्रम्। नमोऽस्तु देवी वाराही जयैकारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवती प्रिये। जयक्रोडास्तु वाराही देवी त्वं च नमाम्यहम्। जय वाराही विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोस्तम्भकरी वन्दे त्वां जिह्वास्तम्भकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योऽग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फट्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाध्याननास्तोत्रं सर्वपापविनाशनं। पठेद्य सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः। महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवराही स्तोत्रं सम्पूर्णम्।